नित्यानन्दं परमसुखदं केवलं ज्ञानमूर्तिं द्वन्द्वातीतं गगनसदृशं तत्त्वमस्यादिलक्ष्यम् एकं नित्यं विमलमचलं सर्वदी साक्षिभूतं भावातीतं त्रिगुणरहितं सद्गुरुं तं नमामि। नित्यानन्देश्वर परमशिवसमारम्भां नित्यानन्देश्वरि पराशक्तिमध्यमाम् अस्मदाचार्यपर्यन्तां वन्दे गुरुपरम्पराम्। ललाटे त्रिपुण्ड्रीनितिलघृतकस्तूरीतिलकः स्फुरन्मालाधारस्फुरितकटिकौपीनवसनः ददानो दुस्तारं शिरसि पनिराजं शशिकलां प्रदीपः सर्वेषाम् अरुणगिरियोगी विजयते। ॐ हृत्पद्ममासनं दद्यात् सहस्रारच्युतामृतैः पाद्यं चरणयोर्दद्यात् मनस्तु अर्घ्यं निवेदयेत्। तेनामृतेन आचमनीयं स्नानीयं तेन च स्मृतम्। आकाशतत्त्वं वस्त्रं स्यात् गन्धः स्यात् गन्धतत्त्वकं चित्तं प्रकल्पयेत् पुष्पं धूपं प्राणान् प्रकल्पयेत्। तेजस्तत्त्वं च दीपातं नैवेद्यं स्यात् सुधाम्बुधिः। अनाहतध्वनिर्घण्टा वायुतत्त्वं च चामरं सहस्रारं भवेत् छत्रं शब्दतत्त्वं च गीतकं नृत्यमिन्द्रियकर्माणि चाञ्चल्यं मनसस्तथा सुमेकलां पद्ममालां पुष्पं नानाविधं तथा अमायाद्यैर्भावपुष्पैः अर्चयेद्भावगोचरम्। अमायं मनहङ्कारम् अरागं ममदं तथा अमोहकं मदम्बं च अद्वैशाक्षोभकौ तथा अमात्सर्यं मलोभं च दशपुष्पं विदुर्बुधाः। अहिंसा परमं पुष्पं पुष्पमिन्द्रियनिग्रहः दयापुष्पं क्षमापुष्पं ज्ञानपुष्पं च पञ्चमम् इति पञ्चदशैर्भावपुष्पैः सम्पूजयेत् भगवन्तं श्रीनित्यानन्दपरमशिवम्। ॐ ह्रीं एतत्पाद्यं सर्वदेवदेवी स्वरूपाय भगवते श्रीनित्यानन्दपरमशिवाय नमः। ॐ ह्रीं एषोऽर्घ्यः सर्वदेवदेवी स्वरूपाय भगवते श्रीनित्यानन्दपरमशिवाय नमः। ॐ ह्रीं इदम् आचमनीयं सर्वदेवदेवी स्वरूपाय भगवते श्रीनित्यानन्दपरमशिवाय नमः। ॐ ह्रीं इदं स्नानीयं सर्वदेवदेवी स्वरूपाय भगवते श्रीनित्यानन्दपरमशिवाय नमः। ॐ ह्रीं इदं वस्तोत्तरीयं सर्वदेवदेवी स्वरूपाय भगवते श्रीनित्यानन्दपरमशिवाय नमः। ॐ ह्रीं एष गन्धः सर्वदेवदेवी स्वरूपाय भगवते श्रीनित्यानन्दपरमशिवाय नमः। ॐ ह्रीं इदं सचन्दनपुष्पं सर्वदेवदेवी स्वरूपाय भगवते श्रीनित्यानन्दपरमशिवाय नमः। ॐ ह्रीं एतानि सचन्दनबिल्वपत्राणि सर्वदेवदेवी स्वरूपाय भगवते श्रीनित्यानन्दपरमशिवाय नमः। ॐ ह्रीं एष धूपः सर्वदेवदेवी स्वरूपाय भगवते श्रीनित्यानन्दपरमशिवाय नमः। ॐ ह्रीं एष दीपः सर्वदेवदेवी स्वरूपाय भगवते श्रीनित्यानन्दपरमशिवाय नमः। ॐ ह्रीं इदं सोपकर्णनैवेद्यं सर्वदेवदेवी स्वरूपाय भगवते श्रीनित्यानन्दपरमशिवाय नमः। ॐ ह्रीं इदं पानातोदकं सर्वदेवदेवी स्वरूपाय भगवते श्रीनित्यानन्दपरमशिवाय नमः। ॐ ह्रीं इदं पुनराचमनीयं सर्वदेवदेवी स्वरूपाय भगवते श्रीनित्यानन्दपरमशिवाय नमः। ॐ कर्पूरगौरं करुणावतारं संसारसारं भुजगेन्द्रहारं सदा वसन्तं हृदयारविन्दे भवं भवानी सहितं नमामि। भवं भवानी सहितं नमामि। भवं भवानी सहितं नमामि। आरात्रिकं समर्पयामि भगवत् श्रीनित्यानन्दपरमशिवचरणकमलेभ्यो नमः। पुष्पाञ्जलिः। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परब्रह्म तस्मै श्रीगुरवे नमः। अखण्डमण्डलाकारं व्याप्तं येन चराचरं तत्पदं दर्शितं येन तस्मै श्रीगुरवे नमः। अज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मीलितं येन तस्मै श्रीगुरवे नमः। अनेकजन्मसम्प्राप्तकर्मबन्धविदाहिने आत्मज्ञानप्रदानेन तस्मै श्रीगुरवे नमः। मन्नाथ श्रीजगन्नाथो मद्गुरु श्रीजगद्गुरुः ममात्मा सर्वभूतात्मा तस्मै श्रीगुरवे नमः। ईश्वरो गुरुरात्मेति मूर्तिभेदविभागिने व्योमवद्व्याप्तदेहाय दक्षिणामूर्तये नमः। नित्यानन्दं परमसुखदं केवलं ज्ञानमूर्तिं द्वन्द्वातीतं गगनसदृशं तत्त्वमस्यादिलक्ष्यम् एकं नित्यं विमलमचलं सर्वदी साक्षिभूतं भावातीतं त्रिगुणरहितं सद्गुरुं तं नमामि। पुष्पाञ्जलिं समर्पयामि भगवत् श्रीनित्यानन्दपरमशिवचरणकमलेभ्यो नमः। ॐ नित्यानन्दम्। ॐ आत्मतत्त्वं शोधयामि स्वदा। ॐ विद्यातत्त्वं शोधयामि स्वदा। ॐ शिवतत्त्वं शोधयामि स्वदा। ॐ हां शिवासनाय नमः। ललाटे त्रिपुण्ड्री नितिलघृतकस्तूरीतिलकः स्फुरन्मालाधारस्फुरितकटिकौपीनवसनः ददानो दुस्तारं शिरसि पनिराजं शशिकलां प्रदीपः सर्वेषाम् अरुणगिरियोगी विजयते। इन्दुनिव पञ्चमुखहस्तदशयुक्तं शूलमृगटङ्कमसि वज्रमभयं स्यात् पाशवरदां कुशमनिज्वलनवामे श्वेतकमलासन सदाशिवस्वरूपम्। ॐ हां शिवमूर्तये नमः। ॐ हां हौं शिवाय नमः। श्रीनित्यानन्देश्वरि पराशक्तिसमेत श्रीनित्यानन्देश्वर परमशिवाय नमः। ध्यायामि आवाहयामि। ॐ हां शिवाय नमः इति आवाहनमुद्रां प्रदर्श्य स्थापन सन्निधान निस्त्रमुद्रां प्रदर्श्य अस्त्राय हुम्पट् इति कालकण्ठिमुद्रां प्रदर्श्य ॐ हां शिवाय नमः इति लिङ्गमुद्रां नमस्कारमुद्रां ॐ ऐं कवचाय हुं इति अवगुण्डनमुद्रां च प्रदर्श्य। ॐ हां हौं शिवाय नमः। श्रीनित्यानन्देश्वरि पराशक्तिसमेत श्रीनित्यानन्देश्वर परमशिवाय नमः। आसनं समर्पयामि। ॐ हां शिवाय नमः। ॐ हां शिवाय स्वदा। ॐ हां शिवाय स्वाहा। श्रीनित्यानन्देश्वरि पराशक्तिसमेत श्रीनित्यानन्देश्वर परमशिवाय नमः। पाद्य आचमनार्घ्यं दत्त्वा। ॐ हां हौं शिवाय नमः। श्रीनित्यानन्देश्वरि पराशक्तिसमेत श्रीनित्यानन्देश्वर परमशिवाय नमः। स्नानं समर्पयामि। स्नानानन्तरम् आचमनीयं समर्पयामि। ॐ हां शिवाय स्वदा। ॐ हां हौं शिवाय नमः। श्रीनित्यानन्देश्वरि पराशक्तिसमेत श्रीनित्यानन्देश्वर परमशिवाय नमः। वस्त्रयज्ञोपवीत उत्तरीयाभरणार्थम् अक्षतान् समर्पयामि। ॐ हां हौं शिवाय नमः। श्रीनित्यानन्देश्वरि पराशक्तिसमेत श्रीनित्यानन्देश्वर परमशिवाय नमः। गन्धान् धारयामि। गन्धस्योपरि हरिद्रा कुङ्कुमचूर्णं समर्पयामि। पुष्पैः पूजयामि। ॐ भवाय देवाय नमः। भवस्य देवस्य पत्न्यै नमः। ॐ शर्वाय देवाय नमः। शर्वस्य देवस्य पत्न्यै नमः। ॐ ईशानाय देवाय नमः। ईशानस्य देवस्य पत्न्यै नमः। ॐ पशुपतये देवाय नमः। पशुपतये देवस्य पत्न्यै नमः। ॐ उग्राय देवाय नमः। उग्रस्य देवस्य पत्न्यै नमः। ॐ रुद्राय देवाय नमः। रुद्रस्य देवस्य पत्न्यै नमः। ॐ भीमाय देवाय नमः। भीमस्य देवस्य पत्न्यै नमः। ॐ महते देवाय नमः। महतो देवस्य पत्न्यै नमः। ॐ हां हौं शिवाय नमः। श्रीनित्यानन्देश्वरि पराशक्तिसमेत श्रीनित्यानन्देश्वर परमशिवाय नमः। अष्टपुष्पपूजां समर्पयामि। ॐ हां हौं शिवाय नमः। श्रीनित्यानन्देश्वरि पराशक्तिसमेत श्रीनित्यानन्देश्वर परमशिवाय नमः। बिल्वपत्रं समर्पयामि। ॐ हास्त्राय नमः। अथ धूपः। ॐ हास्त्राय पट्। ॐ हां हृदयाय नमः। ॐ हां हौं शिवाय नमः। श्रीनित्यानन्देश्वरि पराशक्तिसमेत श्रीनित्यानन्देश्वर परमशिवाय नमः। धूपमाघ्रापयामि। ॐ हां शिवाय स्वदा। अथ दीपः। ॐ हास्त्राय पट्। ॐ हां हृदयाय नमः। ॐ हां हौं शिवाय नमः। श्रीनित्यानन्देश्वरि पराशक्तिसमेत श्रीनित्यानन्देश्वर परमशिवाय नमः। दीपं दर्शयामि। ॐ हां शिवाय स्वदा। अथ नैवेद्यम्। ॐ हास्त्राय पट्। ॐ हां हृदयाय नमः। ॐ हां हौं शिवाय नमः। श्रीनित्यानन्देश्वरि पराशक्तिसमेत श्रीनित्यानन्देश्वर परमशिवाय नमः। नैवेद्यं निवेदयामि। नैवेद्यानन्तरम् आचमनीयं समर्पयामि। ॐ हां शिवाय स्वदा। ॐ हां हौं शिवाय नमः। श्रीनित्यानन्देश्वरि पराशक्तिसमेत श्रीनित्यानन्देश्वर परमशिवाय नमः। ताम्बूलं समर्पयामि। कर्पूरनीराजनम्। ॐ हास्त्राय पट्। ॐ हां हृदयाय नमः। आरात्रिकं कर्पूरगौरं करुणावतारं संसारसारं भुजगेन्द्रहारं सदा वसन्तं हृदयारविन्दे भवं भवानी सहितं नमामि। भवं भवानी सहितं नमामि। भवं भवानी सहितं नमामि। ॐ हां हौं शिवाय नमः। श्रीनित्यानन्देश्वरि पराशक्तिसमेत श्रीनित्यानन्देश्वर परमशिवाय नमः। कर्पूरनीराजनं सन्दर्शयामि। ॐ हां शिवाय स्वदा। ॐ हां हौं शिवाय नमः। श्रीनित्यानन्देश्वरि पराशक्तिसमेत श्रीनित्यानन्देश्वर परमशिवाय नमः। पुष्पाञ्जलिं समर्पयामि। हां हृदयाय नमः। ॐ हैं कवचाय हुं। ॐ हास्त्राय पट्। ॐ यत्किञ्चित् कर्म देवेश सदा सुकृतदुष्कृतं तन्मे शिवपदस्थस्य भुङ्क्ष्व क्षपय शङ्कर। शिवो दाता शिवो भोक्ता शिवः सर्वमिदं जगत् शिवो यदिति सर्वत्र यः शिवः सोऽहमेव तु। ॐ हां हौं शिवाय नमः। ॐ आत्मतत्त्वं शोधयामि स्वदा। ॐ विद्यातत्त्वं शोधयामि स्वदा। ॐ शिवतत्त्वं शोधयामि स्वदा। ॐ पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। ॐ शान्तिः शान्तिः शान्तिः। हरिः ॐ तत्सत्। सर्वं भगवत् श्रीनित्यानन्दपरमशिवपादुकार्पणमस्तु। ॐ नित्यानन्दम्।